सर्वेभ्यः नमो नमः, सुप्रभातं च। अथ भारतीये नाट्यशास्त्रे छन्दोविभागः नाम 14. शृणुमः। यो वागभिनयः पूर्वं मया प्रोक्ता द्विजोत्तमाः, लक्षणं तस्य वक्ष्यामि स्वरव्यञ्जनसम्भवम्। वाचियत्नस्तु कर्तव्यो नाट्यस्यैषा तनुस्मृता, अङ्गनैपथ्यसत्त्वानि वागर्थं व्यञ्जयन्ति हि। वाङ्मयानीह शास्त्राणि वाङ्निष्ठानि तथैव च, तस्माद् वाचः परं नास्ति वाग्हि सर्वस्य कारणम्। नामाख्यातनिपातैरुपसर्गसमासतत्थितैर्युक्तः सन्धिविभक्तिसमेतो विज्ञेयो वाचिकाभिनयः। द्विविधं हि स्मृतं पाठ्यं संस्कृतं प्राकृतं तथा, तयोर्विभागं वक्ष्यामि यथावदनुपूर्वशः। व्यञ्जनानि स्वराश्चैव सन्धयोऽथ विभक्तयः, नामाख्यातोपसर्गाश्च निपातास्तत्थितास्तथा। एतैरङ्गैः समासैश्च नानाधातुसमाश्रयम् विज्ञेयं संस्कृतं पाठ्यं तद्वक्ष्यामि समासतः। अकाराद्याः स्वरा ज्ञेया औकारान्तश्चतुर्दश, हकारान्तानि कादीनि व्यञ्जनानि विदुर्बुधाः। अष्टौ स्थानानि वर्णानाम् उरः कण्ठः शिरस्तथा, जिह्वामूलं च दन्ताञ्च नासिकोष्ठौ च तालु च। अकुहविसर्जनीयाः कण्ठ्याः, इचुयशा स्थालव्याः, ऋडुरशा मूर्धन्याः, लितुलसा दन्त्याः, उपूपध्मानीय ओष्ट्याः, इत्युपध्मानीयः, ख इति जिह्वामूलीयः, ए ऐ कण्ठ्यतालव्यौ, ओ औ कण्ठ्योष्ट्यौ, वकारो दन्त्योष्ट्यः। ङ ञ न न म अनुनासिकाः। विसर्जनीयस्त्वैत् औरस्य इत्येके। सर्वमुखस्थानम् अवर्णम् इत्यपरे। द्वौ द्वौ वर्णौ तु वर्गादौ शशसाश्च त्रयोपरे, अघोषाघोषवन्तस्तु ततोऽन्ये परिकीर्तिताः। वर्गे वर्गे समाख्यातौ द्वौ वर्णौ प्रागवस्थितौ, अघोषा इति ये त्वन्ये सघोषाः सम्प्रकीर्तिताः। एते घोषाः कण्ठौष्ट्यादन्त्यजिह्वान्यासिक्याः, ऊष्माणस्तालव्या विसर्जनीयाश्च बोधव्याः। गघ ङज छ ज्ञ डढ नद धन बभ मय रलवा मता घोषाः। कख चछ तट तथ पफ शश सा इति वर्णेष्वघोषाः स्युः। कख गघङाः कण्ठस्थास्तालुस्थानास्तु चछ जछञाः। डढ डढणा मूर्धन्यास् तथ दथनाश्चैव दन्तस्तथा।
कण्ठस्थाः पफ बभमास्तोष्ट्याः स्युर्दन्त्या लसा अहौ च कण्ठस्थौ तालव्या इचुयशा स्युः ऋजशा मूर्धनि स्थिताग्नेयाः ओ औ कण्ठोष्ठस्था वे ऐकारौ च कण्ठ्यतालव्यौ कण्ठ्यो विसर्जनीयो जिह्वामूलोद्भवः कखयोः पफयोरोष्ठस्थानो भवेदुकारस्तथा स्वरा विवृताः स्पृष्टाः काद्यामान्ताः शशसहकारास्तथा विवृताः अन्तस्थाः संवृतजा ङञनमा नासिकोद्भवाग्नेयाः ऊष्माणश्च शशसः यवरलवर्णास्तथैव चान्तस्थाः जिह्वामूलीयः कः फ उपध्मानीयसज्ञयाग्नेयः कचटतपाः खच्छ ठ थ फा गजडदबाः स्युः सदा कण्ठ्याः कण्ठ्योरस्यान्विद्यात् ख छ ढ ध भान् पाठ्यसम्प्रयोगे तु वेद्यो विसर्जनीयो जिह्वास्थाने स्थितो वर्णः एते व्यञ्जनवर्गाः समासतः संज्ञया कथिताः शब्दप्रयोगविषये स्वरांस्तु भूयः प्रवक्ष्यामि यज्ञस्थानेषु समो विज्ञेयो यः सवर्णसंज्ञोऽसौ य इमे स्वराश्चतुर्दश निर्दिष्टास्तत्र वै दश समानाः पूर्वो ह्रस्वस्तेषां परश्च दीर्घो विधातव्यः इत्थं व्यञ्जनयोगैः स्वरैश्च साख्यातनामपदविहितैः काव्यनिबन्धाश्च स्युर्धातुनिपातोपसर्गैस्तु उद्दिष्टं शब्दानां लक्षणमेतत् समासयोगेन प्रकरणवशात्थितदहं विस्तरतः सम्प्रवक्ष्यामि तत्प्राहुः सप्तविधं षट्कारकसंयुतं प्रथितसाध्यं निर्देशसम्प्रदानापादानप्रभृतिसंज्ञाभिः सम्प्रत्यतीतकालक्रियादिसंयोजितं प्रथितसाध्यं वचनानागतयुक्तं सुसदृशसंयोजनविभक्तं पञ्चशतधातुयुक्तं पञ्चगुणं पञ्चविधमिदं वापि स्वान्याद्यधिकारगुणैरर्थविशेषैर्विभूषितन्यासं प्रातिपदिकार्थलिङ्गैर्युक्तं पञ्चकमिदं ज्ञेयम् आख्यातं पाठ्यकृतं ज्ञेयं नानाश्रयविशेषं प्रातिपदिकार्थयुक्तान् धात्वर्थानुपसृजन्ति ये स्वार्थैः उपसर्गाह्युद्दिष्टास्तस्मात् संस्कारशास्त्रेऽस्मिन् प्रातिपदिकार्थयोगात् धातुच्छन्दो निरुक्तयुक्त्या च यस्मान्निपतन्ति पदे तस्मात् प्रोक्ता निपातास्तु प्रत्ययविभागजनितान् प्रकर्षसंयोगसत्त्ववचनैश्च यस्मात् पूरयतेऽर्थान् प्रत्यय उक्तस्ततस्तस्मात् लोपप्रकृतिप्रत्ययो
प्रत्ययविभागसंयोगसत्त्ववचनैश्च तांस्तान् पूरयतीर्थान् हितो यतस्तत्स्थितस्तस्मात् एकस्य बहूनां वा धातोर्लिङ्गस्य वा पदानां वा यस्माद्विभजन्त्यर्थान् विभक्तयः कीर्तितास्तस्मात् विश्लिष्टश्च स्वरो यत्र व्यञ्जनं वापि योगतः सन्धीयते पदे यस्मात् तस्मात् सन्धिः प्रकीर्तितः वर्णक्रमसम्बन्धः पदैकयोगाच्च वर्णयोगाच्च सन्धीयते च यस्मात् तस्मात् सन्धिः समुद्दिष्टः लुप्तविभक्तिर्नाम्नामेकार्थं संहरन् समासोऽपि तत्पुरुषादिगसज्ञैर्निर्दिष्टः षड्विधो विप्राः एभिः शब्दविधानैर्विस्तारव्यञ्जनार्थसंयुक्तैः पदबन्धाः कर्तव्या निबद्धबन्धास्तु चूर्णा वा विभक्त्यन्तं पदं ज्ञेयं निबद्धं चूर्णमेव च तत्र चूर्णपदस्येह सन्निबोधतलक्षणम् अनिबद्धपदच्छन्दस्तथा चानियताक्षरम् अर्थापेक्ष्यक्षरस्यूतं ज्ञेयं चूर्णपदं बुधैः निबद्धाक्षरसंयुक्तं यदि चेदसमन्वितं निबद्धं तुत्पदं ज्ञेयं प्रमाणनियताक्षरम् एतैर्नानार्थसंयुक्तैः पादैर्वर्णविभूषितैः चतुर्भिस्तु भवेद्युक्तं छन्दो वृत्ताभिधानवत् षड्विंशतिस्मृतान्येभिः पादैश्छन्दांसि संख्यया सममर्थसमं चैव तथा विषममेव च छन्दो ज्ञेयं समासेन त्रिविधं वृत्तमिष्यते नानावृत्तविनिष्पन्ना शब्दस्यैषा तनुस्मृता छन्दोहीनो न शब्दोऽस्ति न छन्दः शब्दवर्जितम् एवं तु भयसंयोगो नाट्यस्योद्योतकः स्मृतः एकाक्षरं भवेदुक्तम् अत्युक्तं द्व्यक्षरं भवेत् मध्यं त्र्यक्षरमित्याहुः प्रतिष्ठा चतुरक्षरा सुप्रतिष्ठा भवेत् पञ्च षड्गायत्री भवेदिह सप्ताक्षरा भवेदुष्णी अष्टौ चानुष्टुभिष्यते नवाक्षरा तु बृहती पङ्क्तिश्चैव दशाक्षरा एकादशाक्षरा त्रिष्टुप् जगति द्वादशाक्षरा त्रयोदशाति जगति शक्वरी तु चतुर्दश दश पञ्चादिशक्वर्या अष्टिः स्यात् षोडशाक्षरा तथा सप्तदशात्यष्टिर्धृतिरष्टादशाक्षरा एकोनविंश अतिधृतिः कृतिर्विंशतिरेव च प्रकृतिश्चैकविंशत्या द्वाविंशत्या कृतिस्तथा विकृतिः स्यात् त्रयोविंशा चतुर्विंशापि संस्कृतिः पञ्चविंशत्याभिकृतिः षड्विंशत्यक्षरोत्कृतिः अथो अधिकाक्षरं छन्दो मालावृत्तमिति स्मृतम् छन्दसां तु तथा ह्येषां भेदाः प्रस्तारयोगतः असङ्ख्येयप्रमाणानि वृत्तान्याहुरतो बुधाः गायत्री प्रभृतित्वेषां
प्रमाणं सम्प्रवक्ष्यते प्रयोगजानि सर्वाणि प्रायशो न भवन्ति हि वृत्तानि च चतुष्षष्टिर्गायत्र्यां कीर्तितानि वै 128 च वृत्तान्युष्णिह्यथोच्यते 55 शते 2 च वृत्तानामप्यनुष्टुभिः शतानि पञ्चवृत्तानां बृहत्या 12 च पङ्क्त्यां सहस्रं वृत्तानां 24 च त्रिष्टुभो 2 सहस्रे च 40 तथाष्ट च सहस्राण्यथ 4 90 षडुत्तरा जगत्यां समवर्णानां वृत्तानामिह सर्वशः 108 सहस्राणि द्व्यधिकानवतिः पुनः जगत्यामतिपूर्वायां वृत्तानां सर्वशो भवेत् 100 सहस्राण्यपि 16 वृत्तानि चैव 4 शक्वत्याः परिसङ्ख्यया 32 सहस्राणि 7 चैव शतानि च 68 वृत्तानि ह्याश्रयन्त्यतिशक्वरीं 65 सहस्राणि सहस्रार्थं च सङ्ख्यया 36 चैव वृत्तानि तथाष्ट्यां गतिदानि तु 31 सहस्राणि वृत्तानां च 270 तथा 100 सहस्रं च छन्दस्यत्यष्टिसंज्ञिते धृत्यामपि हि पिण्डेन वृत्तान्याकल्पितानि तु तज्ञै 100 सहस्रे 201 तथैव च 62 सहस्राणि 40 च योगतः 4 चैव वृत्तानि समसङ्ख्याश्रयाणि तु अतिधृत्यां सहस्राणि 24 च तथा 100 सहस्राणि पञ्चवृत्तशतद्वयम् 88 वृत्तानि वृत्तज्ञैः कथितानि तु कृतौ 100 सहस्राणि 10 प्रोक्तानि सङ्ख्यया 40 तथाष्टौ च सहस्राणि शतानि च 65 वृत्तानां परिमाणतः तथा 100 सहस्राणां प्रकृतौ 20 7 वै गतितान्यत्र 90 सङ्ख्यया सहस्राणि 100 चैकं 250 तथैव च वृत्तानि परिमाणेन वृत्तज्ञैर्गतितानि तु 40 तथैकं च सहस्राणां शतानि तु तथा चेह सहस्राणि 90 चतुरुत्तरा 100 समाख्यातं ह्यावृत्त्यां चतुरुत्तरं ज्ञेया 100 सहस्राणाम् 80 स्त्रिधिका बुधै 88 सहस्राणि वृत्तानां 600 च 8 चैव तु वृत्तानि विकृत्यां गतितानि तु तथा 100 सहस्राणि 67 सप्ततिः 7 चैव सहस्राणि 16 तथा कोटिश्चैवेह वृत्तानि संकृतौ कथितानि वै तथा 100 सहस्राणि 35 सङ्ख्यया 3 कोट्यः सहस्राणि 54 च शतानि 4 तथा 32 प्रतिभागतः वृत्तान्यभिकृतौ चैव छन्दोज्ञैः कथितानि वै 6 कोट्यस्तु सहस्राणि
शतानि ह्येकसप्ततिः अष्टौ चैव सहस्राणि शतान्यष्टौ तथैव च चतुष्षष्टिस्तु वृत्तानि ह्युत्कृतावपि संख्यया सर्वेषां छन्दसामेवं वृत्तानि कथितानि वै त्रिशः कोट्योदश तथा सहस्राणां शतानि तु चत्वारिंशत् तथा द्वे च सहस्राणि दशैव तु सप्तभिः सहितान्येव सप्त चैव शतानि च षड्विंशतिरिहान्यानि व्याख्यातानि समासतः समानि गणनायुक्तिम् आश्रित्य कथितानि वै सर्वेषां छन्दसामेवं त्रिकैर्वृत्तं प्रयोजयेत् ज्ञेया ह्यष्टौ त्रिकास्तत्र स्वसज्ञाभिः पृथक् पृथक् त्रीण्यक्षराणि विज्ञेयस्त्रिकोंशः परिकल्पितः गुरुलघ्वक्षरकृतः सर्ववृत्तेषु नित्यशः गुरुपूर्वो भकारस्यात् मकारस्य गुरुत्रयं जकारो गुरुमध्यस्तु सकारोऽन्तगुरुस्तथा लघुमध्यस्तु रेफः स्यात् तकारोऽन्तलघुस्तथा लघुपूर्वो यकारस्तु नकारस्तु लघुत्रयम् एते ह्यष्टौ त्रिका नाम्ना विज्ञेया ब्रह्मसम्भवाः लाघवार्थं पुनरमि छन्दोमानमवेक्ष्य च अस्वरा सस्वराश्चैव प्रोच्यन्ते वृत्तलक्षणे गुर्वेकं गिति विज्ञेयं तथा लघु लिति स्मृतं नियतः पदविच्छेदो यतिरित्यभिधीयते गुरुदीर्घं प्लुतं चैव संयोगपरमेव च सानुस्वारविसर्गं च तथान्त्यं च लघु क्वचित् गायत्री प्रभृतित्वेषां प्रमाणं सम्प्रवर्तते प्रयोगजानि पूर्वाणि प्रायशो न भवन्ति गायत्र्यां द्वौ त्रिकौ ज्ञेया वुष्णिगेकाक्षराधिका अनुष्टुप्-द्व्यधिका ज्ञेया बृहत्यां तु त्रिकास्त्रयः एकाधिकाक्षरा पङ्क्तिस्त्रिष्टुप् च द्व्यधिकाक्षरा चतुस्त्रिका च जगति सैकादिजगति ततः शक्वरी द्व्यधिका पञ्चत्रिका ज्ञेयातिशक्वरी एकाधिका तथाष्टिश्च द्व्यधिका अत्यष्टिरुच्यते षट्त्रिका धृतिरुत्तिष्ठा ह्यतिपूर्वाधिकाक्षरा कृतिश्च द्व्यधिका प्रोक्ता प्रकृत्यां सप्त वैत्रिकाः आकृतिस्त्वधिकैकेन द्व्यधिका विकृतिस्तथा संकृत्यां तु त्रिकान्यष्टौ सैकात्वभिकृतिर्भवेत् उत्कृतिर्द्व्यधिका चैव विज्ञेया गणमानतः गुर्वेकं ग इति प्रोक्तं गुरुनीगावति स्मृतौ लघ्वेकं ल इति ज्ञेयं लघुनीलावति स्मृतौ द्व्यक्षरादधिकौ पादावन्यौ हीनाक्षरावपि स्वराडिति समाख्याता विराडिति हि सूरिभिः पादो यस्या ऋचश्चैव भवेभेकाधिकाक्षरः समास्त्वन्ये त्रयः पादाः सा भुरुक् सम्प्रकीर्तिता एकाक्षरो नः पादश्चेत् एको यस्या ऋचो भवेत् समाः पादास्त्रयश्चान्ये सा निवृत् सम्प्रकीर्तिता सम्पदाद्यधुना चैषां छन्दसां सम्यगुच्यते सम्पद्विरामः पादश्च देवतास्थानमक्षरं वर्णः स्वरो विधिर्वृत्तं
इति छन्दोगतो विधिः नैवातिरिक्तं हीनं वा यत्र सम्पद्यतेऽक्षरं विधानाच्छन्दसामीशा सम्पदित्यभिसज्ञिता यत्रार्थस्य समाप्तिः स्यात् स विराम इति स्मृतः पादश्च पद्यतेर्धातोश्चतुर्भागः प्रकीर्तितः अज्ञादिदैवतं प्रोक्तं स्थानं द्विविधमुच्यते शरीराश्रयसम्भूतं ऋक्सामाश्रयमेव च शारीरं मन्दसम्भूतं छन्दो गायत्र सज्ञितं कृष्टे मध्यन्दिनं प्रोक्तं त्रैष्टुभं परिकीर्त्यते तृतीयसवनं चातिशीर्षण्यं जागतं हि यत् ह्रस्वं दीर्घं प्लुतं चैव त्रिविधं चाक्षरं स्मृतं श्वेतादयस्तथा वर्णा विज्ञेयाश्चन्दसामिह तारश्चैव हिमन्द्रश्च मध्यमश्च त्रिधा स्वरः ध्रुवाभिधाने चैवास्य सम्प्रवक्ष्यामि लक्षणं विधिः कालकृतश्चैव तथा चार्थकृतोऽपि च वृत्तमर्थसमं चैव समं विषममेव च सर्वेषामेव वृत्तानां तज्ञैर्ज्ञेया गणास्त्रिकाः दिव्यो दिव्येतरश्चैव दिव्यमानुष एव च गायत्र्युष्णिगनुष्टुप् च बृहदि पङ्क्तिरेव च त्रिष्टुप् च जगती चैव दिव्योऽयं प्रथमो गणः तथादिजगती चैव शक्वरी चादिशक्वरी अष्टिरत्यष्टिरपि च धृतिश्चातिधृतिर्गणः कृतिश्च प्रकृतिश्चैव ह्याकृतिर्विकृतिस्तथा संकृत्यभिकृती चैव ह्युत्कृतिर्दिव्यमानुषः एतेषां छन्दसां भूयः प्रस्तारविधिसंश्रयं लक्षणं सम्प्रवक्ष्यामि नष्टमुद्दिष्टमेव च प्रस्तारोऽक्षरनिर्दिष्टो मात्रोक्तश्च तथैव हि द्विकौग्लाविति वर्णोक्तौ मिश्रौ चेत्यपि मात्रिकौ गुरोरधस्तादाद्यस्य प्रस्तारे लघुविन्यसेत् अग्रतस्तु समादेया गुरवः पृष्ठतस्तथा प्रथमं गुरुभिर्वर्णैर्लघुभिस्त्ववसानजं वृत्तं तु सर्वछन्दस्सु प्रस्तारविधिरेष तु गुर्वधस्ताल्लघुं न्यस्य ततो द्विद्वि यथोदितं न्यसेत् प्रस्तारमार्गोऽयम् अक्षरोक्तस्तु नित्यशः मात्रासङ्ख्याविनिर्दिष्टो गणो मात्राविकल्पितः मिश्रौ ग्लाविति विज्ञेयौ पृथक् लक्ष्यविभागतः मात्रागणो गुरुश्चैव लघुनी चैव लक्षितः आर्याणां तु चतुर्मात्रा प्रस्तारः परिकल्पितः गीतकप्रभृतीनां तु पञ्चमात्रस्तथेष्यते वैतालीयं पुरस्कृत्य षण्मात्राद्यास्तथैव च त्र्यक्षरास्तु त्रिकाज्ञेया लघुगुर्वक्षरान्विताः मात्रागणविभागस्तु गुरुलघ्वक्षराश्रयः आद्याद्विगुणिताद्रूपात् द्विद्विरेकं गुरोर्हरेत् द्विगुणं च लघुः कृत्वा संख्यां पिण्डेन निर्दिशेत् आद्यं सर्वगुरुज्ञेयं वृत्तं तु समसंश्रितं कोशे तु सर्वलघ्वन्तं मिश्रैशेषाणि सर्वतः वृत्तानां तु समानानां संख्यां संयोज्य तावतीं राश्यूनामर्थविषमां समासादधिनिर्दिशेत् तां चार्थविषमाणां तु संगुणय्यत्तथा स्फुटं
राश्यूनामभिजानीयात् विषमाणां समासतः एकादिकां तथा संख्यां छन्दसो विनिवेश्यतो यावत् पूर्वं तु पूर्वेण पूरयेदुत्तरं गणम् एवं कृत्वा तु सर्वेषां परेषां पूर्वपूरणं नैधनादेकमेकं तु प्रादिलोम्यक्रियात्मकम् सर्वेषां छन्दसाम्यस्य लघ्वक्षरविनिश्चयं जानीत समवृत्तानां संख्यां संक्षेपतस्तथा वृत्तस्य परिमाणं तु चित्वार्थेन यथाक्रमं न्यसेल्लघुस्तथा सैकम् अक्षरं गुरुचाप्यथ एवं विन्यस्य वृत्तानां नष्टोद्दिष्टविभागतः गुरुलघ्वक्षराणीह सर्वच्छन्दसु दर्शयेत्। इति भारतीये नाट्यशास्त्रे छन्दो विभागः नाम 14 अध्यायः समाप्तः। धन्यवादः।